रूपं कार्यं स्वीकृतम् अस्ति। इदानीम् अध्येतुम् अभिलषितं काव्यम् अस्ति मेघदूतम् इत्याख्यम्। अस्य कर्तुः कालिदासस्य विषये मया वक्तव्यं किमपि नास्ति इति अहं जानामि। अस्मिन् गणे स्थिताः सर्वेपि तस्य विषये जानन्ति एव इति ममापि विश्वासः अस्ति। अतः तस्य विषये अधिकं किमपि न वदामि। तेन च कविकुलगुरुणा कालिदासेन 7 काव्यानि रचितानि इति प्रसिद्धिः अस्ति। तत्र महाकाव्यद्वयं, नाटकत्रयं, खण्डकाव्यद्वयम् इति प्रसिद्धिः। तत्र एकं तु ऋतुसंहारनामकं, यत्र ऋतूनामेव वर्णनं कृतम् अस्ति, तादृशम् एकं खण्डकाव्यम्। अन्यच्च खण्डकाव्यमस्ति इदं मेघदूतनामकम्। यद्यपि आकारेण अत्यन्तं लघुः अस्ति एषः ग्रन्थः, खण्डकाव्यम् अस्ति, महाकाव्यं नास्ति। महाकाव्यस्य कश्चन खण्डः इत्यपि वक्तुं शक्येत। इत्युक्ते महान् विस्तरः नास्ति, कश्चन प्रसङ्गः, केचन एव श्लोकाः। खण्डकाव्यं किञ्चित् अस्ति। किन्तु अस्य महत् वैशिष्ट्यमस्ति। मल्लिनाथः पञ्चमहाकाव्यानां व्याख्यानं लिखितवान् अस्ति। तेन सह मेघदूतस्यापि व्याख्यानं लिखितवान् अस्ति। एकया दृष्ट्या इदमपि तत् समकक्ष्यमेव इति सः मतवान् इति वयम् अनुमातुं शक्नुमः। अस्य काव्यस्य वैशिष्ट्यम् इदमस्ति, यद्यपि तत्पूर्वं सन्देशकाव्यं न आसीत् इति न, किन्तु एतस्य काव्यस्य प्रादुर्भावस्य अनन्तरं काव्य सन्देशकाव्यम् इत्येकं प्रस्थानमेव प्रवृत्तम् अभवत्। काव्येषु कश्चन प्रकारः, सन्देशकाव्यम् इत्येव कश्चन प्रकारः परिगणनीयः इति आपतितम्। पूर्वमपि सन्देशः आसीदेव इत्यत्र वेदेपि कुत्रचित् अस्ति इति वदन्ति। श्रीमद् रामायणे प्रभुः श्रीरामः सीतां प्रति सन्देशं प्रेषयति हनुमद्वारा। सीतापि रामं प्रति प्रेषयति, वयं जानीमः एव। एवमेव महाभारते नलदमयन्त्योः या कथा अस्ति, तस्यां कथायां हंसद्वारा सन्देशप्रेषणं तदपि वयं जानीमः एव। जातककथासु अपि कुत्रचित् सन्देशप्रेषणमस्ति इत्यपि श्रूयते। जैनकविः कश्चन कालिदासात् पूर्वमपि सन्देशकाव्यं रचितवान् आसीत् इत्यपि श्रूयते। अस्तु नाम, तथापि कालिदासेन मेघदूतं यदा रचितम् अभवत्,
तदनन्तरं काव्यजगति सन्देशकाव्यम् इति कश्चन प्रकारः एव नितरां प्रसिद्धः अभवत्। बहवः कवयः बहूनि सन्देशकाव्यानि रचितवन्तः। अत्याधुनिकाः इदानीन्तनाः अपि विविधानि सन्देशकाव्यानि रचयन्तः एव सन्ति। तस्मात् कारणात् एव उक्तम् एतस्य काव्यस्य महत् वैशिष्ट्यमस्ति। मल्लिनाथीयम् इति एकं वाक्यं प्रसिद्धम् अस्ति। श्लेषालङ्कारस्य उदाहरणरूपेण इदं वाक्यं वदन्ति कदाचित्। माघे मेघे गतं वयः। से वाक्यस्य अर्थद्वयम्। माघे नाम माघमासे, मेघे नाम मेघानां मध्ये मेघसमूहे वयः गतं। वयः इति शब्दः सकारान्त नपुंसकलिङ्गः वयस्य शब्दः पक्षी इत्यर्थे। वयः गतं माघे मेघे वयः गतं। माघमासे मेघानां मध्ये कश्चन पक्षी गतः इति एकः अर्थः। द्वितीयः अर्थः अस्ति माघकाव्यं यदस्ति, शिशुपालवधनामकं माघकाव्यं यदस्ति तस्य तथैव मेघदूतस्य च अध्ययने प्रवृत्तस्य जनस्य संपूर्णं वयः एव व्यतीतम् अभवत्। इत्युक्ते अत्यन्तं लघु काव्यम् इति दृश्यते, किन्तु अस्य पठनार्थम् अध्ययनार्थं कियान् दीर्घः कालः अपेक्षितः, तावता महता कालेन अध्येतुं योग्याः अंशाः अपि अत्र सन्ति इति अनेन ज्ञातं भवति। भवतु नाम एतादृशं विशिष्टं काव्यं यच्च काव्यं सन्देशकाव्यपरम्परायाः मूलम् अभवत्, तादृशस्य काव्यस्य अध्ययनं कर्तुं वयमिदानीम् उद्युक्ताः स्मः। आरम्भे अहम् इदं निवेदयितुम् इच्छामि भवत्सु, अत्र यत् पाठनं क्रियते इदं तु एकया दृष्ट्या अस्ति बालपाठनं। किमर्थमिति चेत् वक्तापि बालः एव, अहं चिन्तयामि श्रोतारः अपि बालाः एव। बालः इत्यनेन वयसा इति न वदामि, अहमिदानीम् इदमिदानीं सीनियर् सिटिजन् जातः अस्मि अहम्। तथापि ज्ञानदृष्ट्या अस्माकं तु बाल्यमेव अस्ति। तादृशः बालः एतत् पाठयति, श्रोतारः अपि तादृशाः एव इति चिन्तयित्वा प्राथमिकं पाठनम् अत्र क्रियते। कालिदासस्य काव्यानाम् अन्यदेकं वैशिष्ट्यम् अत्र स्मर्तुं योग्यम्। तत् किमिति चेत् कालिदासस्य यत्किमपि काव्यं स्वीक्रियतां नाम तत् बालान् उद्दिश्य अपि पाठयितुं शक्यते। बालबोधः यथा भवेत् तथा सामान्यम् अर्थमेव कथयन्तः वयम् अग्रे गन्तुं शक्नुमः। प्रौढस्तरे विदुषां स्तरे पाठनीयम् आपतितं चेत् तस्मिन्नपि स्तरे बहवः अर्थाः तत्र प्रतीयन्ते, बहु चिन्तनं करणीयं भवति।
शास्त्रार्थ विचाराः अपि तत्र निबद्धाः भवन्ति, तान् सर्वान् संगृह्य तस्मिन् स्तरे अपि पाठयितुं शक्यते। ये एतेषु काव्येषु कृतपरिश्रमाः सन्ति अस्मद्गुरवः, ते तस्मिन् प्रौढस्तरे एतत् काव्यं स्वीकृत्य एकैकं श्लोकं स्वीकृत्य घण्टाः यावत् पाठयन्ति। मम परममित्रं शतावधानी रा गणेशः वा, गुरवः वेम्पटी कुटुम्बशास्त्रिणः वा, आचार्याः राधावल्लभ त्रिपाठिनः वा, तत्सदृशाः विद्वांसः वा, एतेषु एकैकं श्लोकं स्वीकृत्य घण्टां यावत् पाठयेयुः। तादृशं पाठनम् अत्र न इष्टम्, न शक्यमपि। अतः अत्र तु पाठनं यदस्ति इदमस्ति बालपाठनं। श्लोकानां सामान्यः अर्थः अत्र कथ्यते। मध्ये मध्ये मम स्पष्टता निमित्तं मल्लिनाथ व्याख्यानस्य काश्चन पंक्तयः कदाचित् उच्चेरन् समल्लिनाथ व्याख्यानमपि न पाठ्यते। बहवः अंशाः ततः स्वीक्रियन्ते। अतीव सरलया भाषया मया यत् अवगतम् अस्ति तत् अवगमयितुं मया कश्चन यत्नः क्रियते। अतः महती प्रतीक्षा न क्रियताम् इति आदावेव अहं निवेदनं कर्तुम् इच्छामि। एतावतीं पीठिकाम् उक्त्वा काव्यस्य आरम्भमेव कुर्मः। यद्यपि अस्मिन् काव्ये मेघदूते प्रायः 20,100 श्लोकाः सन्ति। पूर्वमेघे उत्तरमेघे च मिलित्वा तावन्तः श्लोकाः सन्ति। किन्तु तेषां सर्वेषामपि पाठनं कदाचित् अत्र न भवेत्। यावच्छक्यम् अधिकान् श्लोकान् चित्वा चितानां श्लोकानां पाठनम् इदानीम् अत्र क्रियते। एकैकस्यापि श्लोकस्य पाठनं यदा क्रियते तदा सः श्लोकः अस्माकं सर्वेषां दृष्टिगोचरः भवति। भवद्भ्यः PDF प्रेषितमपि अस्ति इति मन्ये। तत् पश्यन्तः वयं स्वयं अभ्यासं कुर्वन्तः अग्रे गच्छामः। प्रथमः श्लोकः अस्ति मेघदूतस्य प्रथमः श्लोकः एषः अस्ति। मंदाक्रांता इति छन्दः, तेन छन्दसा रचितम् अस्ति एषः श्लोकः। एतस्य श्लोकस्य कथनक्रमः एकैकत्र एकविधः भवितुमर्हति। सामान्यतः कर्णाटके वयं येन क्रमेण पठामः तेन क्रमेण अहं पठामि। भवन्तः स्वराज्ये यः क्रमः अस्ति तेन क्रमेण अनन्तरं पठितुं शक्नुवन्ति। प्रथमः श्लोकः अस्ति कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमत्तः शापेनास्तंगमित महिमा वर्षभोग्येण भत्तुः यक्षश्चक्रे जनकतनया स्नान पुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु इति प्रथमः श्लोकः अस्ति। आरंभे मया किंचित् कथनीयमस्ति।
अस्य मेघदूतस्य कथा वस्तु वयं जानीमः। महाकाव्यस्य वस्तु इव अत्यन्तं सुदीर्घं कथा वस्तु अत्र नास्ति। कश्चन यक्षः, शापग्रस्तः कश्चन यक्षः, सः रामगिरिः इति स्थाने तिष्ठति। सः आषाढस्य प्रथम दिवसे मेघं पश्यति। सः तदा सः झटिति तस्य प्रियां विशेषतया स्मरति। तामुद्दिश्य मया सन्देशः प्रेषणीयः। न्यूनातिन्यूनम् अहं जीवामि इति सन्देशः प्रेषणीयः। यदि एतमपि सन्देशं न प्रेषयेयं तर्हि मम पत्न्याः जीविते एव संशयः भवति इति कृत्वा सः सन्देशं प्रेषयितुम् इच्छति मेघं दृष्ट्वा। मेघमेव दूतं कृत्वा तस्य द्वारा सन्देशं प्रेषयितुम् इच्छति। सन्देशं स्वीकृत्य तेन गन्तव्यं। गन्तव्यं चेत् तेन गमनमार्गः ज्ञातव्यः। अतः सः पूर्वमेघे गन्तव्यस्य मार्गस्य विवरणं करोति। अनेन प्रकारेण भवता गन्तव्यम्, एतेन मार्गेण गन्तव्यम् इति मार्गस्य विवरणं करोति पूर्वमेघे। अनन्तरम् उत्तरमेघे तु सः तत्र गत्वा अलकानगरं गत्वा, हिमालये अलकानगरम् अस्ति, अलकानगरं गत्वा तत्र भवता किं वक्तव्यं प्रेयसीम् उद्दिश्य, कान्ताम् उद्दिश्य सः सन्देशं वदति। सः सन्देशः उत्तरमेघे अस्ति। कथाभागः, कथावस्तु एतावदेव अस्ति। तद् कालिदासः कथं निरूढवान् अस्ति, वस्तु निर्वहणं कथं कृतवान् अस्ति, वस्तु विन्यासं कथं कृतवान् अस्ति इत्यादिकं वयं क्रमशः जानीमः। प्रथमः श्लोकः इदानीम् उच्चारितः एव। पदविभागं करोमि सकृत्। कश्चित् कान्ताविरह गुरुणा स्वाधिकारात् प्रमत्तः शापेन अस्तंगमित महिमा वर्षभोग्येन भर्तुः यक्षः चक्रे जनकतनया स्नान पुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु। एवं पदविभागः। प्रायः अस्माकं कवयः सर्वेपि परम्पराम् अनुसरन्ति। काव्यस्य आदौ मंगलाचरणं कुर्वन्ति, आमुखं कुर्वन्ति। तच्च मुखम् आशीर्नमस्क्रिया वस्तुनिर्देशो वापि तन्मुखम्। कुत्रचित् आशीरूपेण भवति, कुत्रचित् नमस्क्रियारूपेण भवति। रघुवंशमहाकाव्ये कालिदासः वागर्थाविव संपृक्तौ इति पार्वती परमेश्वरयोः नमस्कारं कृतवान् अस्ति। कुत्रचित् वस्तुनिर्देशः क्रियते, वर्णनीयस्य वस्तुनः निर्देशः क्रियते। यथा कुमारसम्भव महाकाव्ये अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौतोयनिधिवः पगाह्य स्थितपृथिव्या इव मानदण्डः इति। तत्र कालिदासः केवलं वस्तुनिर्देशरूपम् आमुखं कृतवान् अस्ति। तद्वदेव अस्मिन्नपि मेघदूताख्ये खण्डकाव्येपि
वस्तु निर्देश रूपं मंगलाचरणं कृतमस्ति। अत्रापि सः वस्तु निर्दिशति। किं वस्तु निर्दिशति इति चेत् कश्चित् यक्षः रामगिर्याश्रमेषु वसतिं चक्रे। यः कोऽपि कश्चन जनः यक्षः रामगिर्याश्रमेषु वासं कृतवान् इति वस्तुनः निर्देशं केवलं करोति प्रथमश्लोके। अत्र एकं वैशिष्ट्यमस्ति। कः वासं करोति इति चेत् कश्चित्, सः कः इति तस्य नाम कालिदासेन उक्तं नास्ति, मल्लिनाथेन अपि उक्तं नास्ति, किन्तु व्याख्यानकाराः यत्र कुत्रचित् यत्किञ्चित् अन्विष्य किमपि किमपि लिखितवन्तः भवन्ति। केचन लिखन्ति हेममाली इति तस्य नाम इति कुत्रचित् व्याख्याने अस्ति इति केचन वदन्ति। भवतु नाम, कालिदासः एकया दृष्ट्या प्रसिद्धः यः मार्गः आसीत्, काव्यं किञ्चित् लिख्यते चेत् तत्रत्यः नायकः महान् एव भवेत्, पुराणपुरुषः भवेत्, ऐतिहासिकः पुरुषः भवेत्, धीरोदात्तः भवेत् इत्यादि यः विश्वासः आसीत् तस्य भञ्जनम् अत्र कृतवान् अस्ति। कश्चित् इति यक्षः इति लिखति। कश्चित् यक्षः, कश्चित् यक्षः सः रामगिर्याश्रमेषु वसतिं चक्रे। सः यक्षः कीदृशः इति चेत् स्वाधिकारात् प्रमत्तः। स्वस्य यः अधिकारः, अधिकारः शब्दस्य अत्र तु अर्थः भवति तस्य कर्तव्यं, तेन कर्तव्यं यद् करणीयमासीत् तद्विषये सः प्रमत्तः जातः। प्रमत्तः नाम प्रमादं कृतवान् अस्ति। कस्मिंश्चित् प्रसंगे सः स्वस्य कर्तव्यस्य विषये दोषं प्रमादम् आचरितवान् अस्ति। अतः स्वाधिकारात् प्रमत्तः कश्चन यक्षः अस्ति। तस्मात् कारणेन सः शापं प्राप्तवान् अस्ति। कस्मात् शापं प्राप्तवान् अस्ति इति चेत् भर्तुः सकाशात्। तस्य भर्ता, भर्ता कः इति चेत् कुबेरस्य भर्ता एषः अस्ति। अतः स्वामी तु अस्ति कुबेरः। अतः कुबेरस्य शापेन एषः स्वाधिकारात् प्रमत्तः एषः यक्षः भर्तुः कुबेरस्य शापेन कियत् दीर्घकालिकः सः शापः इति चेत् वर्षभोग्येण भर्तुः शापेन। कियत् कालपर्यन्तम् अस्य शापस्य अनुभवनं करणीयम् इति चेत् एकवर्षं यावत्। ततः एकं दिनमपि न्यूनं नास्ति। अतः वर्षभोग्यम् अस्ति। वर्षभोग्येण भर्तुः शापेन किं जातं तेन शापेन इति चेत् शापेन अस्तङ्गमित महिमा। अस्य यक्षस्य यः महिमा आसीत् सः महिमा सर्वः अपि इदानीम् अस्तङ्गमितः अस्ति। अस्तङ्गतः न स्मर्तव्यम्, अस्तङ्गमितः अस्ति। कुबेरः बुद्ध्या तस्य महिमा यः अस्ति सः महिमा दूरं गच्छतु इति शापं दत्तवान् अस्ति। भर्तुः शापेन अस्तङ्गमित महिमा। पुनः सः शापः कीदृशः इति चेत् कान्ताविरह गुरुणा। तस्य इदानीं कान्तायाः विरहः अस्ति। कान्ता नाम प्रियापि पत्नी अपि सा कान्ता अस्ति। कान्तायाः विरहः अस्ति। कान्तायाः विरहेण एषः शापः इदानीं गुरुः जातः अस्ति। गुरुशब्दस्य अर्थः लिख्यते दुर्भरः, दुस्तरः,
एकवर्षस्य अवधिः कथं यापनीयः इति महती चिन्ता अस्ति। अतः कान्ताविरहगुरुणा शापेन भर्तुः वर्षभोगे भोग्येन शापेन अस्तंगमित महिमास्ते अयं यक्षः। सः यक्षः रामगिर्याश्रमेषु वसतिं चक्रे। कुत्र? रामगिर्याश्रमेषु। रामगिरिः नाम कः, कुत्र अस्ति तद्विषये महान् विवादः इदानीमपि अस्ति। किन्तु प्रायः नागपुर समीपे रामटेकम् इति यदस्ति, सत्र यः गिरिः अस्ति सः एव रामगिरिः इति बहूनां निर्णयः। तो मध्यप्रदेशे अन्यः कश्चन गिरिः अस्ति, सः इति अन्येषां कथनम् अस्तु नाम। रामगिरिः अस्ति, तत्र आश्रमाः सन्ति, तेषु आश्रमेषु रामगिर्याश्रमेषु सः वसतिं चक्रे। ते च रामगिर्याश्रमाः कीदृशाः इति चेत् जनकतनया स्नान पुण्योदकेषु स्निग्धच्छायासु। तत्र स्निग्धच्छाया तरुषु तत्र कीदृशाः तरवः वृक्षाः सन्ति इति चेत् स्निग्धच्छाया। तत्र अत्यन्तं स्निग्धाः ते वृक्षाः। स्नेहः इति कश्चन गुणः अस्ति। स्नेहः नाम पिष्टस्य वा मृत्तिकायाः वा पिण्डीभवन हेतुः स्नेहः इति कथ्यते। तादृश स्नेहसहिताः छायातरवः, छाया प्रधानाः तरवः छायातरवः। तत्र पुष्पादिकं फलादिकं कदाचित् अधिकं न स्यात्, छाया अत्यधिका भवत्येव। छाया प्रधानाः तरवः यत्र सन्ति तादृशाः रामगिर्याश्रमाः। पुनः एकं विशेषणमस्ति, जनकतनया स्नान पुण्योदकेषु। जनकतनयायाः सीतादेव्याः वाससमये सा तत्र स्नानं कृतवती आसीत्, तादृशेषु तीर्थेषु स्नानं कृतवती आसीत्। अतः तादृशाः तीर्थाः यत्र सन्ति तादृशाः रामगिर्याश्रमाः। रामगिर्याश्रमेषु वसतिं चक्रे। अन्तिमम् एकं विशेषणं वदामि। आश्रमेषु इति बहुवचनस्य प्रयोगः कृतः अस्ति, एकस्मिन् आश्रमे न। किमर्थम् इति चेत् यदा महत् दुःखं भवति, महती चिन्ता भवति, मनुष्यः एकत्र एव चिरं स्थातुं न शक्नोति। एकत्र तिष्ठति, अत्र सुखं नास्ति इति अन्यत्र गच्छति, तत्र तिष्ठति, ततः अन्यत्र गच्छति, निरन्तरं इतस्ततः आहिण्डमानः भवति। तर्हि कश्चित् यक्षः भर्तुः शापेन अस्तंगमित महिमा कश्चित् यक्षः रामगिर्याश्रमेषु जनकतनया स्नान पुण्योदकेषु स्निग्धच्छाया तरुषु रामगिर्याश्रमेषु वसतिं चक्रे। तस्य यक्षस्य विषये विशेषणद्वयमस्ति। स्वाधिकारात् प्रमत्तः इत्येकम्, अस्तंगमित महिमा इति अन्यदपि विशेषणमस्ति। तादृशः यक्षः रामगिर्याश्रमेषु वसतिं चक्रे। समयः जातः, अद्य एकः एव श्लोकः समाप्तः अस्ति। श्वः द्वितीयं तृतीयं च, परश्वः बुधवासरे द्वितीयं तृतीयं शक्यं चेत् चतुर्थं श्लोकमपि वयं पश्यामः। अद्य एतावदुक्त्वा समापयामि। नमो नमः।